जय श्री कुल देवता। जब जीवन में अंधकार, आलस्य, रोग और असफलता घेर लें, तब सूर्य नारायण का स्मरण ही सबसे बड़ा प्रकाश बनता है। आदित्य मंडल स्तोत्र के 11 पाठ का नित्य श्रद्धा से श्रवण करने से तेज, बल, स्वास्थ्य और आत्मविश्वास का जागरण होता है। जो भी सूर्य के दोष, नेत्र रोग, मानसिक भ्रम या कार्य बाधा से पीड़ित हो, वे इस स्तोत्र को नियमित सुने। श्री आदित्य मंडल स्तोत्रम्। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहं। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं, यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरं। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं, त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः, पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा, दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहं। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं, यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरं। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं, त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः, पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा, दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहं। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं, यत्कृता पीडनं सर्वं। तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं। त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसो हरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसो हरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं। ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधा विवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहम्। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरम्। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधाविवर्जितः। नमामि सविता देवम् आदित्यानां पतिं प्रभुं मण्डलस्थं महातेजं लोकनाथं नमाम्यहं। विश्वस्य जीवनं त्वं हि ग्रहाणां त्वं हि कारणं यत्कृता पीडनं सर्वं तच्छयं मे भवत्विह। त्रैलोक्यदीपकं देवं भास्करं रविमीश्वरम् आरोग्यं देहि मे नित्यं ज्ञानं च बुद्धिवर्धनं। रक्तवर्णं महाबाहुं सप्ताश्वरथसंस्थितं तमसोहरणं नित्यं त्वां नमामि दिवाकरं। धर्मः त्वं कर्म त्वं चैव सत्यं त्वं चापि पावनं त्वयि दृष्टे च मे चित्तं पापान्मुक्तिं लभे क्षिप्रं। पूर्वे पातु सहस्रांशुः दक्षिणे त्वं विवस्वतः पश्चिमे पातु मार्तण्ड उत्तरे पातु चण्डराट्। जले स्थले तथाकाशे विषमे दुर्गे पथे सर्वतः पातु मां नित्यं त्वमेव परमेश्वरः। चक्षुषां तेजसां स्वामी सर्वाङ्गं रक्ष मां सदा। दारिद्र्यं दुःखदौर्भाग्यं हरेण त्वं नमो नमः। इदं स्तोत्रं पठेन्नित्यम् आदित्यमण्डलस्य च स भवेत् सुखसंयुतः शत्रुबाधाविवर्जितः। श्री आदित्यमण्डलस्तोत्रं श्री सूर्यार्पणमस्तु।